हवामहे गणपतिं हवामहे कविं हवामहे कविं हवामहे हवामहे कविं कवीनां कविं हवामहे हवामहे कविं कवीनां पमश्रवस्तमं कवीनां कवीनां पमश्रवस्तमं पमश्रवस्तममित्युपमश्रवः ज्येष्ठराजं ब्रह्मणां ज्येष्ठराजं ब्रह्मणो ब्रह्मणां ज्येष्ठराजं ब्रह्मणां ज्येष्ठराजमिति ज्येष्ठराजं ब्रह्मणो ब्रह्मणस्पते पदे ब्रह्मणां ब्रह्मणस्पते पदे ब्रह्मणो ब्रह्मणस्पदापदे ब्रह्मणो ब्रह्मणस्पदा नमस्ते रुद्ररुद्रते नमो नमस्ते रुद्राय रुद्रमन्यवे रुद्ररुद्रमन्यव उतो मन्यवे रुद्ररुद्रमन्यव उतो मन्यवे उतो तेत उतो मन्यवे उतो तेत उतो तकिशवेत उतो तकिशवे तकिशवे नमो नम इषवेते तकिशवे नमः नमो नम इषवे नमः इति नमः नमस्ते ते नमो नमस्ते अस्तु ते नमो नमस्ते अस्तु ते अस्तु धन्वने अस्तु ते अस्तु धन्वने अस्तु धन्वने बाहुभ्यां धन्वने अस्तु धन्वने बाहुभ्यां धन्वने बाहुभ्यामुदोत बाहुभ्यां धन्वने बाहुभ्यामुदोत बाहुभ्यामुदते बाहुभ्यामिति बाहुभ्यामुदते नमो नमस्तमुदोते नमः नमो नमस्ते ते नमः इति नमः ते जायाते ऐषुरिषस्ते शिवतमा शिवतमेशस्ते शिवतमा शिवतमेषु शिवतमा शिवकुं शिवतमेषु शिवतमा शिवं शिवतमा शिवं बभूव शिवतमा शिवं बभूव तमेति शिवतमा शिवं बभूव शिवं बभूव ते बभूव शिवं बभूव ते धनुस्ते बभूव ते धनुः धनुस्ते ते धनुः धनुरिति धनुः शिवा शरव्या शरव्याया तव तवया शरव्याया तवतया नो नस्तया तवतया नः शिवा रुद्रते रुद्र शिवा तनोस्तनोः शिवा रुद्र शिवा तनोस्तनोः शिवा तनूरघोरा तनोः शिवा तनूरघोरा तनोस्तनोरघोरा पापकाशिन्य घोरा तनोस्तनोरघोरा पापकाशिनी घोरा पापकाशिन्य घोरा पापकाशिनी तयानो नस्तया नस्तनुवा नो नस्तनुवा शन्तमया तनुवा नो नस्तनुवा शन्तमया तनुवा शन्तमया गिरिशन्त
गिरिसन्त सन्तमया तनुवा तनुभा सन्तमया गिरिसन्ता सन्तमया गिरिसन्त गिरिसन्त सन्तमया सन्तमया गिरिसन्ताभ्यभिरिसन्त सन्तमया सन्तमया गिरिसन्ताभि सन्तमये सन्तमया गिरिसन्ताभ्यभिरिसन्त गिरिसन्ताभिजाकशी हिजाकशी गिरिसन्त गिरिसन्ताभिजाकशी शान्ते गिरिसन्ता हिजाकशी हिजाकशी ह्यभिजाकशी जाकशीति जाकशीः ज्ञानिषं गिरिसन्त गिरिसन्ते संज्ञानिषं गिरिसन्ता गिरिसन्त गिरिसन्ते शुमिषुं गिरिसन्त हस्ते हस्ते गिरिसन्ते शुमिषुं गिरिसन्त हस्ते गिरिसन्त हस्ते हस्ते गिरिसन्त गिरिसन्त हस्ते बिभर्षि बिभर्षि हस्ते गिरिसन्त गिरिसन्त हस्ते बिभर्षि गिरिसन्तेति गिरिसन्ता हस्ते बिभर्षि बिभर्षि हस्ते हस्ते बिभर्ष्यस्तवे अस्तवे बिभर्षि हस्ते हस्ते बिभर्ष्यस्तवे विभर्षस्तवे अस्तवे बिभर्षि विभर्षस्तवे अस्तव इत्यस्तवे शिवाङ्गिरित्र गिरित्र शिवागुं शिवाङ्गिरित्रतां ताङ्गिरित्र शिवागुं शिवाङ्गिरित्रताम् गिरित्रदां गुरु गुरुतां गिरित्रदां गुरु गिरित्रेति गिरित्रा गुरु गुरुतां गुरु मामा गुरुतां गुरु मा कुरु कुरु मा हिकुंसेर् हिकुंसेर् मा कुरु कुरु मा हिकुंसेर् हिकुंसेर् मामा हिकुंसेः पुरुषं पुरुषकं हिकुंसेर् मामा हिकुंसेः पुरुषं पुरुषं पुरुषकं हिकुंसेर् हिकुंसेः पुरुषं जगत् जगत् पुरुषकं हिकुंसेर् हिकुंसेः पुरुषं जगत् पुरुषं पुरुषं जगत् जगत् शिवेन वचसा वचसा शिवेन शिवेन वचसात्मा वचसा शिवेन शिवेन वचसात्मा वतसात्त्वा वतसात्त्वा गिरिश गिरिशत्वा वतसात्त्वा गिरिशा गिरिश गिरिशत्वात्मा गिरिशाच्छाच्छ गिरिशत्वात्मा गिरिशाच्छ गिरिश गिरिशाच्छा वदामसि वदामस्यच्छ गिरिश गिरिशाच्छा वदामसि वदामसि वदामस्यच्छाच्छा वदामसि वदामसीति वदामसि नो यथा यथा नः सर्वगुं सर्वं नो यथा यथा नः सर्वम् नः सर्वगुं सर्वं नो नः सर्वमिदित् सर्वं नो नः सर्वमित् सर्वमिदित् सर्वगुं सर्वमिद्जगज्जगदित् सर्वगुं सर्वमिद्जगत् जगज्जगदिति जगदयक्ष्ममयक्ष्मं जगदिति जगदयक्ष्मं जगदयक्ष्ममयक्ष्मं जगज्जगदयक्ष्मगुं सुमना सुमनामयक्ष्मं जगज्जगदयक्ष्मगुं सुमना यक्ष्मगुं सुमना सुमना यक्ष्ममयक्ष्मगुं सुमना असदसत् सुमना यक्ष्ममयक्ष्मगुं सुमना असत् सुमना असदसत् सुमना सुमना असत् सुमना इति सुमना असदित्यसत् वोचतधिभक्ताधिभक्ता वोचतध्यवोचतधिभक्ता अधिभक्ता भोजनभोजनधिभक्ता प्रथमः प्रथमो अधिभक्ता भोजनभोजनधिभक्ता प्रथमः प्रथमः प्रथमो अधिभक्ताधिभक्ता प्रथमो दैत्योदैत्यः प्रथमोऽधिभक्ताधिभक्ता प्रथमो दैत्यः अधिभक्तेत्यधिभक्ता दैत्यो दैत्यः प्रथमः प्रथमो दैत्योऽभिषग्भिषग्दैत्यः प्रथमः प्रथमो दैत्योऽभिषग् दैत्योऽभिषग्भिषग्दैत्यो दैत्योऽभिषगिति भिषग् हेकष्टजाहेन हेकष्टसर्वान् सर्वागिष्टाहेन हेकष्टसर्वान् सर्वान् सर्वागिष्टद सर्वान् जम्भयन् जम्भयन् सर्वागिष्टद सर्वान् जम्भयन् सर्वान् जम्भयन् जम्भयन् सर्वान् सर्वान् जम्भयन् सर्वाः सर्वा जम्भयन् सर्वान् सर्वान् जम्भयन् जम्भयन् सर्वाः सर्वा जम्भयन् जम्भयन् सर्वाष्टद सर्वा जम्भयन् जम्भयन् सर्वाष्टद सर्वाः सर्वाष्टयातु धान्यो यातु धान्यष्ट सर्वाः सर्वाष्टयातु धान्यः यातु धान्यो यातु धान्यश्च जयातु धान्यः यातु धान्यैति यातु धान्यः यो असावसौर्यस्ताम्रस्ताम्रो असावसौर्यस्ताम्रस्ताम्रो यस्ताम्रो अरुणो अरुणस्ताम्रो यस्ताम्रो अरुणः अरुणस्ताम्रस्ताम्रो अरुण उदोतारुणस्ताम्रस्ताम्रो अरुण उदा अरुण उदोतारुणो अरुण
सुमङ्गलः सुमङ्गलो बद्धः सुमङ्गलः मङ्गल इति सुमङ्गलः ये इमामिमाञ्च चेवागुं रुद्रा रुद्रा इमाञ्च चेवागुं रुद्रा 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 इमामिमागुं रुद्रा अभितो रुद्रा इमामिमागुं रुद्रा अभितः अभितो रुद्रा रुद्रा अभितो दिक्षु दिक्षभितो रुद्रा रुद्रा अभितो दिक्षु दिक्षभितो अभितो दिक्षश्रिता श्रिता दिक्षभितो अभितो दिक्षश्रिता दिक्षश्रिता दिक्षु दिक्षश्रिता सहस्रशः सहस्रशो दिक्षु दिक्षुश्रिता सहस्रशः श्रिता श्रिता सहस्रशो भाव सहस्रशः श्रिता श्रिता सहस्रशो भाव सहस्रशः सहस्रशो मेषामेषामपसहस्रशः सहस्रशो वैषा सहस्रश इति सहस्रामेषामेषा कुम्भेडो हेड एषामपवेषा कुम्भेडः एषा कुम्भेडो हेड एषामेषा कुम्भेड इमहे हेड एषामेषा कुम्भेड इमहे हेडो हेड इमहे इति इमहे असावसंयो वसत्पत्यवसत्पतियो असावसंयो वसत्पते वसत्पत्यवसत्पतियो यो वसत्पति नीलग्रीवो नीलग्रीवो वसत्पतियो यो वसत्पति नीलग्रीवः नीलग्रीवो नीलग्रीवो वसत्पत्यवसत्पति नीलग्रीवो विलोहितो विलोहितो नीलग्रीवो वसत्पत्यवसत्पति नीलग्रीवो विलोहितः सत्पदे नीलग्रीवो विलोहितो विलोहितो नीलग्रीवो नीलग्रीवो विलोहितः नीलग्रीव इति नीलाग्रीवः लोहितः तैनमेन मुतो तैनं गोपा गोपा तेन मुतो तैनं गोपाः गोपा एनमेनं गोपा अदर्शन् गोपा एनमेनं गोपा अदर्शन् गोपा अदर्शन् गोपा गोपा अदर्शन् गोपा गोपा अदर्शन् गोपा इति गोपाः विश्वा विश्वैनमुतो तैनं विश्वा विश्वा विश्वैनमेनं विश्वा भूतानि भूतानि विश्वैनमेनं विश्वा भूतानि भूतानि विश्वा विश्वा भूतानि सस भूतानि विश्वा विश्वा भूतानि सह भूतानि भूतानि सदृष्टो दृष्टः स भूतानि भूतानि सदृष्टः दृष्टः स दृष्टो मृडयाति दृष्टः स दृष्टो मृडयाति दृष्टो मृडयाति दृष्टो दृष्टो मृडयाति नो मृडयाति दृष्टो मृडयाति नः मृडयाति नः इति नः अस्तु नमो अस्तु नीलग्रीवाय नीलग्रीवायास्तु नमो अस्तु नीलग्रीवाय नीलग्रीवायास्तु नीलग्रीवाय सहस्राक्षाय नीलग्रीवायास्तु नीलग्रीवाय सहस्राक्षाय नीलग्रीवाय सहस्राक्षाय नीलग्रीवाय सहस्राक्षाय मेढुषे सहस्राक्षाय नीलग्रीवाय सहस्राक्षाय मेढुषे नीलग्रीवायेति नीलग्रीवाय सहस्राक्षाय मेढुषे सहस्राक्षाय मेढुषे सहस्राक्षायेति सहस्र अक्षाय इति मेढुषे अथो ये अथो ये अस्यास्य येथो अथो ये अस्या इत्यथो ये अस्यास्य ये अस्य सत्त्वानो अस्य ये अस्य सत्त्वानः सत्तानो अस्यास्य सत्तारोहमहगुं सत्तानो अस्यास्य सत्तारोहमहगुं सत्तानस्तेभ्यो हगुं सत्तानस्तत्तारोहन्तेभ्यः हन्तेभ्यस्तेभ्यो हमहन्तेभ्यो करमकरन्तेभ्यो हमहन्तेभ्यो करम् तेभ्यो करमकरन्तेभ्यस्तेभ्यो करन्नमो करन्तेभ्यस्तेभ्यो करन्नमः नमो करमकरन्नमः इति नमः प्रप्रमुञ्च धन्वनो मुञ्च प्रप्रमुञ्च धन्वनः धन्वनस्त्वन्वन् धन्वनो मुञ्च धन्वनस्त्वम्
धन्वनस्त्वं त्वं धन्वनो धन्वनस्त्वमुभयोरुभयोस्त्वं धन्वनो धन्वनस्त्वमुभयोरुभयोस्त्वं त्वमुभयोरात्मयोरात्मयोरुभयोस्त्वं हस्ते हस्ते ते ते हस्ते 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 ते हस्तऋषभो हस्ते ते हस्तऋषभः ऋषभो हस्ते हस्तऋषभः परापरेषभो हस्ते हस्तऋषभः परापरेषभ ऋषभः परातास्ताः परेषभ ऋषभः परातास्ताः परापराता भगवो भगवस्ताः परापराता भगवः भगवो भगवस्तास्ता भगवो भगवस्तास्ता भगवो भगवो भगवेति बपा सहस्राक्षसतेषु देशतेषु दे सहस्राक्षत्तन्तकं सहस्राक्षसतेषु दे सहस्राक्षसतेषु देशतेषु दे सहस्राक्षसहस्राक्षसतेषु दे सहस्राक्षेति सहस्राक्षसतेषु इति शतायुषु दे सञ्जानाकुं सञ्जानान् निषेद्य निषेद्य सञ्जानां मुखा मुखा सञ्जानान् निषेद्य निषेद्य सञ्जानां मुखा सञ्जानां मुखा मुखा सञ्जानाकुं सञ्जानां मुखा शिवः शिवो मुखा सञ्जानाकुं सञ्जानां मुखा शिवः शिवः शिवो मुखा मुखा शिवो नो नः शिवो मुखा मुखा शिवो नः शिवो नो नः शिवः शिवो नः सुमना सुमना नः शिवः शिवो नः सुमना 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 नो नः सुमना भव भव सुमना नो नः सुमना भव सुमना भव भव सुमना सुमना भव सुमनानिति सोमना भवेति भव धनुर्वेद्यं वेद्यं धनुः कवर्तिनः कवर्तिनो धनुर्वेद्यं वेद्यं धनुः कवर्तिनः वेद्यं धनुः कवर्तिनः कवर्तिनो धनुः कवर्तिनो विशल्यो विशल्यः कवर्तिनो धनुः कवर्तिनो विशल्यः विशल्यो विशल्यः कवर्तिनः कवर्तिनो विशल्यो बाणवान् बाणवान् विशल्यः कवर्तिनः कवर्तिनो विशल्यो बाणवान् विशल्यो बाणवान् बाणवान् विशल्यो विशल्यो बाणवागुं कुतो बाणवान् विशल्यो विशल्यो बाणवागुं कुतो विशल्य इति विशल्यः बाणवागुं कुतो बाणवान् बाणवागुं कुतो बाणवानिति बाणवाने सन्नस्यास्याने सन्नने सन्नस्येष वैषवो अस्याने सन्नने सन्नस्येषवः अस्येषव ऋषभो अस्यास्येषव आभुराभुरिषभो अस्यास्येषव आभुषव आभुराभुरिषभ ऋषभ आभुरस्यास्याभुरिषभ ऋषभ आभुरस्याभुरस्याभुराभुरस्य निषङ्गधिरस्याभुराभुरस्य निषङ्गधिः निषङ्गधिरस्यास्य निषङ्गधिः निषङ्गधिरिति निषङ्गधिः याते याते हेतिस्ते याते हेतिः हेतिर्हेतिस्ते ते हेतिं मेघुष्टम मेघुष्टम हेतिस्ते ते हेतिं मेघुष्टम हेतिर्मेघुष्टम मेघुष्टम हेतिर्हेतिर्मेघुष्टम हस्ते हस्ते मेघुष्टम हेतिर्हेतिर्मेघुष्टम हस्ते मेघुष्टम हस्ते हस्ते मेघुष्टम मेघुष्टम हस्ते बभूव बभूव हस्ते मेघुष्टम मेघुष्टम हस्ते बभूव मेघुष्टमेति मेघुः हस्ते बभूव बभूव हस्ते हस्ते बभूव ते बभूव हस्ते हस्ते बभूव ते बभूव बभूव ते धनुर्धनुस्ते बभूव बभूव ते धनुः धनुर्धनुस्ते ते धनुः धनुरिति धनुः अस्मान् प्रजातयास्मान् विश्वतो विश्वतो अस्मान् प्रजातयास्मान् विश्वतः विश्वतो विश्वतो अस्मान् अस्मान् विश्वतस्पन्दं विश्वतो अस्मान् अस्मान् विश्वतस्पन् विश्वतस्पन्दं विश्वतो विश्वतस्त्वम लक्ष्मया लक्ष्मया त्वं विश्वतो विश्वतस्त्वम लक्ष्मया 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 त्वं लक्ष्मया परिवर्य लक्ष्मया त्वं लक्ष्मया परिक्ष्मया परिवर्य लक्ष्मया लक्ष्मया परिभुज भुज लक्ष्मया लक्ष्मया परिभुजा भुज भुज परिपरिभुजा भुजा नमस्ते ते
ते नमो नमस्ते अस्तु ते अस्तु ते ते अस्तायुधायायुधायास्तु ते ते धृष्टवे धृष्टवे नाततायायुधायायुधाया नातताय धृष्टवे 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 नातताया नातताय धृष्टवे धृष्टव इति धृष्टवे भाभ्यामुतो भाभ्यामुभाभ्यामुतते तमुतो भाभ्यामुभाभ्यामुतते ते नमो नमस्त उतोत ते नमः ते नमो नमस्ते ते नमो बाहुभ्यां बाहुभ्यां नमस्ते ते नमो बाहुभ्यां नमो बाहुभ्यां नमो नमो बाहुभ्यां तव तव बाहुभ्यां नमो नमो बाहुभ्यां तव बाहुभ्यां तव धन्वने धन्वने तव बाहुभ्यां तव धन्वने बाहुभ्यामिति बाहुभ्यां धन्वने धन्वने तव धन्वने इति धन्वने परिते परिपरिते धन्वनो धन्वनस्ते परिपरिते धन्वनः ते धन्वनो धन्वनस्ते ते धन्वनो हेतिर्हेतिर्धन्वनस्ते ते धन्वनो हेतिः धन्वनो हेतिर्हेतिर्धन्वनो धन्वनो हेतिरस्मानस्मान् हेतिर्धन्वनो धन्वनो हेतिरस्मान् हेतिरस्मानस्मान् हेतिर्हेतिरस्मान् वृणक्तु वृणक्त्वस्मान् हेतिर्हेतिरस्मान् वृणक्तु अस्मान् वृणक्तु वृणक्त्वस्मानस्मान् वृणक्तु विश्वतो विश्वतो वृणक्त्वस्मानस्मान् वृणक्तु विश्वतः विश्वतो विश्वतो वृणक्तु वृणक्तु विश्वतः विश्वत इति विश्वतः योथो अथो यनिषुधिरिषुधिर्योथो अथो यनिषुधिः अथो इत्यथो यनिषुधिरिषुधिर्यो यनिषुधिस्तवतवे शुधिर्यो यनिषुधिस्तव शुधिस्तवतवे शुधिरिषुधिस्तवार आदे तवे शुधिरिषुधिस्तवारे अवार आदे तमतवारे अस्मदस्मदारे तमतवारे अस्मद् अस्मदस्मदार आरे अस्मन्निन्यस्मदार आरे अस्मन्नि अस्मन्निन्यस्मदस्मन्निधे हिधे हिन्यस्मदस्मन्निधे हिधे निनिधे हितं तं धे निनिधे हितं हितं तं धे हिधे हितं अमिधितं नमो हिरण्यवाहवे हिरण्यवाहवे नमो नमो हिरण्यवाहवे सेनान्ये सेनान्ये हिरण्यवाहवे नमो नमो हिरण्यवाहवे सेनान्ये हिरण्यवाहवे सेनान्ये सेनान्ये हिरण्यवाहवे हिरण्यवाहवे सेनान्ये दिशां दिशां सेनान्ये हिरण्यवाहवे हिरण्यवाहवे सेनान्ये दिशां हिरण्यवाहवे हिरण्यवाहवे सेनान्ये दिशां दिशां सेनान्ये सेनान्ये दिशां च दिशां सेनान्ये सेनान्ये दिशां च सेनान्ये सेनान्ये दिशां च पतये पतये च दिशां दिशां च पतये पतये च पतये नमो नमस्पतये च पतये नमः पतये नमो नमस्पतये पतये नमो नमः वृक्षेभ्यो वृक्षेभ्यो नमो नमो वृक्षेभ्यो हरिकेशेभ्यो हरिकेशेभ्यो वृक्षेभ्यो नमो नमो वृक्षेभ्यो हरिकेशेभ्यः वृक्षेभ्यो हरिकेशेभ्यो हरिकेशेभ्यो वृक्षेभ्यो वृक्षेभ्यो हरिकेशेभ्यो पशूनां हरिकेशेभ्यो वृक्षेभ्यो वृक्षेभ्यो हरिकेशेभ्यः हरिकेशेभ्यः पशूनां पशूनां हरिकेशेभ्यो हरिकेशेभ्यः पशूनां पतये पतये पशूनां हरिकेशेभ्यो हरिकेशेभ्यः पशूनां हरिकेशेभ्यः हरिकेशेभ्यः पशूनां पतये पतये पशूनां पशूनां पतये नमो नमस्पतये पशूनां पशूनां पतये नमः नमो नमस्पतये पतये नमो नमः सस्पिण्डराय सस्पिण्डराय नमो नमः सस्पिण्डराय त्वषीमते त्वषीमते सस्पिण्डराय नमो नमः सस्पिण्डराय त्वषीमते सस्पिण्डराय त्वषीमते त्वषीमते सस्पिण्डराय सस्पिण्डराय त्वषीमते पथीनां पथीनां त्वषीमते सस्पिण्डराय सस्पिण्डराय त्वषीमते पथीनां पथीमते पथीनां पथीनां त्वषीमते त्वषीमते पथीनां पतये पतये पथीनां त्वषीमते त्वषीमते पथीनां पतये पथीनां पतये पतये पथीनां पथीनां पतये नमो नमस्पतये पथीनां पथीनां पतये नमः नमो नमस्पतये पतये नमो नमः
बभ्रुषाय नमो नमो बभ्रुषाय विव्याधिने विव्याधिने बभ्रुषाय नमो नमो बभ्रुषाय विव्याधिने बभ्रुषाय विव्याधिने विव्याधिने बभ्रुषाय बभ्रुषाय विव्याधिने नानामन्नानां विव्याधिने बभ्रुषाय बभ्रुषाय विव्याधिने नानाविव्याधिने नानामन्नानां विव्याधिने विव्याधिने नानां पतये पतये नानां विव्याधिने विव्याधिने नानां पतये विव्याधिन इति विव्याधिने नानां पतये पतये नानामन्नानां पतये नमो नमस्पतये नानामन्नानां पतये नमः नमो नमस्पतये पतये नमो नमः हरिकेशाय हरिकेशाय नमो नमो हरिकेशायोपवीतिन उपवीतिने हरिकेशाय नमो नमो हरिकेशायोपवीतिने हरिकेशायोपवीतिन उपवीतिने हरिकेशाय हरिकेशायोपवीतिने पुष्टानां पुष्टानामुपवीतिने हरिकेशाय हरिकेशायोपवीतिने पुष्टानां हरिकेशायेति हरिकेशाय उपवीतिने पुष्टानां पुष्टानामुपवीतिन उपवीतिने पुष्टानां पतये पतये पुष्टानामुपवीतिन उपवीतिने पुष्टानां पतये पुष्टानां पतये पतये पुष्टानां पुष्टानां पतये नमो नमस्पतये पुष्टानां पुष्टानां पतये नमः पतये नमो नमस्पतये पतये नमो नमः भवस्य भवस्य नमो नमो भवस्य हेत्यै हेत्यै भवस्य नमो नमो भवस्य हेत्यै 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 भवस्य भवस्य हेत्यै जगतां जगदाकं हेत्यै भवस्य भवस्य हेत्यै जगता हेत्यै जगतां जगदाकं हेत्यै हेत्यै जगतां पतये पतये जगताकं हेत्यै हेत्यै जगतां पतये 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 जगतां जगतां पतये नमो नमस्पतये जगतां जगतां पतये नमः पतये नमो नमस्पतये पतये नमो नमः नमः रुद्राय रुद्राय नमो नमो रुद्राय तथाविन आतताविने रुद्राय नमो नमो रुद्राय तथाविने रुद्राय तथाविन आतताविने रुद्राय रुद्राय तथाविने क्षेत्राणां क्षेत्राणामातताविने रुद्राय रुद्राय तथाविने क्षेत्राणां क्षेत्राणां क्षेत्राणामातताविन आतताविने क्षेत्राणां पतये पतये क्षेत्राणामातताविन आतताविने क्षेत्राणां पतये तथाविने क्षेत्राणां पतये पतये क्षेत्राणां क्षेत्राणां पतये नमो नमस्पतये क्षेत्राणां क्षेत्राणां पतये नमः नमो नमस्पतये पतये नमो नमः सूताय सूताय नमो नमः सूताय हन्त्याय हन्त्याय सूताय नमो नमः सूताय हन्त्याय सूताय हन्त्याय हन्त्याय सूताय सूताय हन्त्याय मदानां मदानां हन्त्याय सूताय सूताय हन्त्याय मदानां हन्त्याय मदानां मदानां हन्त्याय हन्त्याय मदानां पतये पतये मदानां हन्त्याय हन्त्याय मदानां पतये मदानां पतये पतये मदानां मदानां पतये नमो नमस्पतये मदानां मदानां पतये नमः पतये नमो नमस्पतये पतये नमो नमः रोहिताय रोहिताय नमो नमो रोहिताय स्थपतये स्थपतये रोहिताय नमो नमो रोहिताय स्थपतये रोहिताय स्थपतये स्थपतये रोहिताय रोहिताय स्थपतये वृक्षाणां वृक्षाणां स्थपतये रोहिताय रोहिताय स्थपतये स्थपतये वृक्षाणां वृक्षाणां स्थपतये स्थपतये वृक्षाणां पतये पतये वृक्षाणां स्थपतये स्थपतये वृक्षाणां पतये वृक्षाणां पतये पतये वृक्षाणां वृक्षाणां पतये नमो नमस्पतये वृक्षाणां वृक्षाणां पतये नमः पतये नमो नमस्पतये पतये नमो नमः मन्त्रिणे मन्त्रिणे नमो नमो मन्त्रिणे वाणिजाय वाणिजाय मन्त्रिणे नमो नमो मन्त्रिणे वाणिजाय मन्त्रिणे वाणिजाय वाणिजाय मन्त्रिणे मन्त्रिणे वाणिजाय कक्षाणां कक्षाणां वाणिजाय मन्त्रिणे मन्त्रिणे वाणिजाय कक्षाणां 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 वाणिजाय वाणिजाय कक्षाणां पतये पतये कक्षाणां वाणिजाय वाणिजाय कक्षाणां पतये कक्षाणां पतये पतये कक्षाणां कक्षाणां पतये नमो नमस्पतये कक्षाणां कक्षाणां पतये नमः नमो नमस्पतये पतये नमो नमः नमो नमः भुवन्तये भुवन्तये नमो
नमो नमो भुवन्तये वारिवस्कृताय वारिवस्कृताय भुवन्तये नमो नमो भुवन्तये वारिवस्कृताय भुवन्तये वारिवस्कृताय वारिवस्कृताय भुवन्तये भुवन्तये वारिवस्कृताय औषधीनां वारिवस्कृताय भुवन्तये भुवन्तये वारिवस्कृताय वारिवस्कृताय औषधीनां वारिवस्कृताय वारिवस्कृताय औषधीनां पतये पतय औषधीनां वारिवस्कृताय वारिवस्कृताय औषधीनां पतये वारिवस्कृतायेति वारिवः कृताय औषधीनां पतये पतय औषधीनां पतये नमो नमस्पतय औषधीनां पतये नमः पतये नमो नमस्पतये पतये नमो नमः उच्चैर्घोषाय नमो नमः उच्चैर्घोषाय क्रन्दयत उच्चैर्घोषाय नमो नमः उच्चैर्घोषाय क्रन्दयते क्रन्दयत उच्चैर्घोषाय क्रन्दयते वद्देनां क्रन्दयत उच्चैर्घोषाय क्रन्दयते वद्देनां क्रन्दयत क्रन्दयते वद्देनां पतये पतये वद्देनां क्रन्दयते वद्देनां पतये क्रन्दयत क्रन्दयते पतये पतये वद्देनां पतये नमो नमस्पतये वद्देनां पतये नमः पतये नमो नमस्पतये पतये नमो नमः कृत्स्नवीताय नमो नमः कृत्स्नवीताय धावते कृत्स्नवीताय नमो नमः कृत्स्नवीताय धावते कृत्स्नवीताय धावते सत्त्वनागुं धावते कृत्स्नवीताय धावते कृत्स्नवीतायेति कृत्स्नवीताय धावते सत्त्वनागुं धावते सत्त्वनां पतये पतये सत्त्वनां धावते सत्त्वनां पतये पतये सत्त्वनाकुं सत्त्वनां पतये नमो नमस्पतये सत्त्वनाकुं सत्त्वनां पतये नमः नमो नमस्पतये पतये नमः इति नमः सहमानाय नमो नमः सहमानाय निर्व्याधिने सहमानाय नमो नमः सहमानाय निर्व्याधिने सहमानाय निर्व्याधिन आव्याधिनीनामाव्याधिनीनां निर्व्याधिने सहमानाय निर्व्याधिन आव्याधिनीनां निर्व्याधिने आव्याधिनीनां पतये पतय आव्याधिनीनां निर्व्याधिन आव्याधिनीनां पतये आव्याधिनीनां पतये पतय आव्याधिनीनां पतये नमो नमस्पतय आव्याधिनीनां पतये नमः पतये नमो नमस्पतये पतये नमो नमः ककुभाय नमो नमः ककुभाय निषङ्गिणे ककुभाय नमो नमः ककुभाय निषङ्गिणे ककुभाय निषङ्गिणे स्तेनानां निषङ्गिणे ककुभाय निषङ्गिणे निषङ्गिणे स्तेनानां पतये स्तेनानां निषङ्गिणे स्तेनानां पतये स्तेनानां पतये स्तेनानां पतये नमो नमस्पतये स्तेनानां पतये नमः नमो नमस्पतये पतये नमो नमः निषङ्गिणे नमो नमो निषङ्गिण इषुधिमते निषङ्गिणे नमो निषङ्गिण इषुधिमते निषङ्गिणे इषुधिमते तस्कराणां इषुधिमते निषङ्गिण इषुधिमते तस्कराणां इषुधिमते तस्कराणां इषुधिमते तस्कराणां पतये तस्कराणां इषुधिमते तस्कराणां पतये पतये तस्कराणां पतये नमो नमस्पतये तस्कराणां पतये नमः नमो नमस्पतये पतये नमो नमः वञ्चते नमो वञ्चते परिवञ्चते नमो वञ्चते परिवञ्चते
परिवञ्चते वञ्चते परिवञ्चते स्तायोनां परिवञ्चते वञ्चते वञ्चते परिवञ्चते स्तायोनां परिवञ्चते परिवञ्चते स्तायोनां पतये पतये स्तायोनां परिवञ्चते परिवञ्चते स्तायोनां पतये इति परिवञ्चते स्तायोनां पतये पतये स्तायोनां पतये नमो नमस्पतये स्तायोनां पतये नमः नमो नमस्पतये पतये नमो नमः निचेतवे निचेतवे नमो नमो निचेतवे परिचराय परिचराय निचेतवे नमो नमो निचेतवे परिचराय निचेतवे परिचराय परिचराय निचेतवे निचेतवे परिचरायारण्यानां परिचराय निचेतवे निचेतवे परिचरायारण्यानां निचेतवे निचेतवे परिचरायारण्यानां परिचराय परिचरायारण्यानां पतये पतये रण्यानां परिचराय परिचरायारण्यानां पतये परिचरायारण्यानां पतये पतये रण्यानां पतये नमो नमस्पतये रण्यानां पतये नमः नमो नमस्पतये पतये नमो नमः स्काविभ्यो नमो नमस्काविभ्यो जिघागुं सद्भ्यो जिघागुं सद्भ्यस्काविभ्यो नमो नमस्काविभ्यो जिघागुं सद्भ्यः जिघागुं सद्भ्यो जिघागुं सद्भ्यस्काविभ्यस्काविभ्यो जिघागुं सद्भ्यो मुष्टदां मुष्टदां जिघागुं सद्भ्यस्काविभ्यस्काविभ्यो जिघागुं सद्भ्यो मुष्टदामिभ्यैति सकाविभ्यः जिघागुं सद्भ्यो मुष्टदां मुष्टदां जिघागुं सद्भ्यो मुष्टदां पतये पतये मुष्टदां जिघागुं सद्भ्यो मुष्टदां पतये जिघागुं सद्भ्य इति जिघागुं सदेभ्यः मुष्टदां पतये पतये मुष्टदां पतये नमो नमस्पतये मुष्टदां पतये नमः पतये नमो नमस्पतये पतये नमो नमः शिवद्धो शिवद्धो नमो नमो शिवद्धो नक्तं नक्तमशिवद्धो नमो नमो शिवद्धो नक्तम् शिवद्धो नक्तं नक्तमशिवद्धो शिवद्धो नक्तं चरद्धश्चरद्धो नक्तमशिवद्धो शिवद्धो नक्तं चरद्धः इत्यशिवतेभ्यः चरद्धश्चरद्धो नक्तं नक्तं चरद्धः प्रकृन्तानां चरद्धो नक्तं चरद्धः प्रकृन्तानां चरद्धश्चरद्धः प्रकृन्तानां पतये पतये प्रकृन्तानां चरद्धश्चरद्धः प्रकृन्तानां पतये प्रकृन्तानां पतये पतये प्रकृन्तानां पतये नमो नमस्पतये प्रकृन्तानां पतये नमः प्रकृन्तानामिति प्राकृन्तानां पतये नमो नमस्पतये पतये नमो नमः उष्णेशिने नमो नमः उष्णेशिने गिरिधराय गिरिधरायो उष्णेशिने नमो नमः उष्णेशिने गिरिधराय उष्णेशिने गिरिधराय गिरिधरायो उष्णेशिने गिरिधराय कुलुञ्चानां गिरिधरायो उष्णेशिने गिरिधराय कुलुञ्चानां गिरिधराय कुलुञ्चानां गिरिधराय गिरिधराय कुलुञ्चानां पतये पतये कुलुञ्चानां गिरिधराय गिरिधराय कुलुञ्चानां पतये गिरिधरायेति गिरिधरायां पतये पतये कुलुञ्चानां पतये नमो नमस्पतये कुलुञ्चानां पतये नमः नमो नमस्पतये पतये नमो नमः नमः इषुमद्भ्यो नमो नमः इषुमद्भ्यो धन्वामिभ्यो इषुमद्भ्यो नमो नमः इषुमद्भ्यो धन्वामिभ्यः इषुमद्भ्यो धन्वामिभ्यश्च धन्वामिभ्य इषुमद्भ्यो धन्वामिभ्यश्च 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 वोपश्च धन्वामिभ्यो धन्वामिभ्यश्च धन्वामिभ्य इति धन्वामिभ्यः वोपश्च तभो नमो नमो पश्च तभो नमः नमो नमो भो नमो नमः नमो नमः आतन्वानेभ्यो नमो नमः आतन्वानेभ्यः प्रतिदधानेभ्यः आतन्वानेभ्यो नमो नमः आतन्वानेभ्यः प्रतिदधानेभ्यः प्रतिदधानेभ्यः आतन्वानेभ्यः प्रतिदधानेभ्यश्च प्रतिदधानेभ्यः आतन्वानेभ्यः प्रतिदधानेभ्यश्च आतन्वानेभ्यश्च
प्रतिदधानेभ्यः प्रतिदधानेभ्यश्चवो वश्चप्रतिदधानेभ्यः प्रतिदधानेभ्यश्चवः प्रतिदधानेभ्य इति प्रतिदधानेभ्यः वश्चतवो नमो नमो वश्चतवो नमः नमो नमो वो नमो नमः नमो नमः आयच्छद्भ्य आयच्छद्भ्यो नमो नमः आयच्छद्भ्यो विसजद्भ्यो विसजद्भ्य आयच्छद्भ्यो नमो नमः आयच्छद्भ्यो विसजद्भ्यः आयच्छद्भ्यो विसजद्भ्यो विसजद्भ्य आयच्छद्भ्य आयच्छद्भ्यो विसजद्भ्यश्च विसजद्भ्य आयच्छद्भ्य आयच्छद्भ्यो विसजद्भ्यश्च आयच्छद्भ्य इत्यायच्छद्भ्यः विसजद्भ्यश्च विसजद्भ्यो विसजद्भ्यश्च वो वश्च विसजद्भ्यो विसजद्भ्यश्च वः विसजद्भ्य इति विसृजतेभ्यः वश्च नमो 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 वश्च नमो नमः नमो नमो वो नमो नमः नमो नमः नमोऽस्यद्भ्यो नमो नमोऽस्यद्भ्यो विद्यद्भ्यो विद्यद्भ्योऽस्यद्भ्यो नमो नमोऽस्यद्भ्यो विद्यद्भ्यः स्यद्भ्यो विद्यद्भ्यो विद्यद्भ्योऽस्यद्भ्यो स्यद्भ्यो विद्यद्भ्यश्च विद्यद्भ्यो स्यद्भ्यो स्यद्भ्यो विद्यद्भ्यश्च अस्यद्भ्य इत्यस्यद्भ्यः विद्यद्भ्यश्च विद्यद्भ्यो विद्यद्भ्यश्च वो वश्च विद्यद्भ्यो विद्यद्भ्यश्च वः विद्यद्भ्य इति विद्यद्भ्यः वश्च नमो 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 वश्च नमो नमः नमो नमो वो नमो नमः नमो नमः आसीनेभ्य आसीनेभ्यो नमो नमः आसीनेभ्यश्च जानेभ्यश्च जानेभ्य आसीनेभ्यो नमो नमः आसीनेभ्यश्च जानेभ्यः आसीनेभ्यश्च जानेभ्यश्च जानेभ्य आसीनेभ्य आसीनेभ्यश्च जानेभ्यश्च दशजानेभ्य आसीनेभ्य आसीनेभ्यश्च जानेभ्यश्च जानेभ्यश्च दशजानेभ्यश्च जानेभ्यश्च वो वश्च जानेभ्यश्च वः नमो नमो वश्चतभो नमः नमो नमो वो नमो नमः स्वमद्धस्वमद्धो नमो नमः स्वमद्धो जाग्रद्भ्यो जाग्रद्भ्यस्वमद्धो नमो नमः स्वमद्धो जाग्रद्भ्यः जाग्रद्भ्यो जाग्रद्भ्यस्वमध्यस्वमद्धो जाग्रद्भ्यश्च जाग्रद्भ्यस्वमध्यस्वमद्धो जाग्रद्भ्यश्च स्वमद्ध इति स्वमद्भ्यः जाग्रद्भ्यश्च जाग्रद्भ्यो जाग्रद्भ्यश्च वो वश्च जाग्रद्भ्यो जाग्रद्भ्यश्च वः जाग्रद्भ्य इति जाग्रद्भ्यः वश्च नमो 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 वश्च नमो नमः नमो नमो वो नमो नमः नमो नमः नमस्तिष्ठद्भ्यस्तिष्ठद्भ्यो नमो नमस्तिष्ठद्भ्यो धावद्भ्यो धावद्भ्यस्तिष्ठद्भ्यो नमो नमस्तिष्ठद्भ्यो धावद्भ्यः तिष्ठद्भ्यो धावद्भ्यो धावद्भ्यस्तिष्ठद्भ्यस्तिष्ठद्भ्यो धावद्भ्यश्च धावद्भ्यस्तिष्ठद्भ्यस्तिष्ठद्भ्यो धावद्भ्यश्च तिष्ठद्भ्य इति तिष्ठद्भ्यः धावद्भ्यश्च धावद्भ्यो धावद्भ्यश्च वो वश्च धावद्भ्यो धावद्भ्यश्च वः धावद्भ्य इति धावद्भ्यः वश्च नमो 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 वश्च नमो नमः नमो नमो वो नमो नमः नमो नमः सभाभ्यः सभाभ्यो नमो नमः सभाभ्यः सभापतिभ्यः सभापतिभ्यः सभाभ्यो नमो नमः सभाभ्यः सभापतिभ्यः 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 सभाभ्यः सभाभ्यः सभापतिभ्यश्च सभापतिभ्यः सभाभ्यः सभाभ्यः सभापतिभ्यश्च सभापतिभ्यश्च सभापतिभ्यः सभापतिभ्यश्च वो वश्च सभापतिभ्यः सभापतिभ्यश्च वः सभापतिभ्य इति सभापतिभ्यः नमो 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 वश्च नमो नमः नमो नमो वो नमो नमः नमो नमः श्रेभ्यो श्रेभ्यो नमो नमो अश्रेभ्यो श्रवदिभ्यो श्रवदिभ्यो श्रेभ्यो नमो नमो अश्रेभ्यो श्रवदिभ्यः श्रेभ्यो श्रवदिभ्यो श्रवदिभ्यो श्रेभ्यो श्रेभ्यो श्रवदिभ्यश्च श्रवदिभ्यो श्रेभ्यो श्रेभ्यो श्रवदिभ्यश्च अश्रवदिभ्यश्च श्रवदिभ्यो श्रवदिभ्यश्च वो वश्चाश्रवदिभ्यो श्रवदिभ्यश्च वः अश्रवदिभ्य इत्यश्रवदिभ्यः वश्च नमो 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 वश्च नमो नमः नमो नमो वो नमः इति नमः व्यासनेभ्यो नमो नमः व्यासनेभ्यो विरुद्धन्नेभ्यो विरुद्धन्नेभ्यः व्यासनेभ्यो नमो नमः व्यासनेभ्यो विरुद्धन्नेभ्यः व्याधिनेभ्यो विविध्यन्तेभ्यो विविध्यन्तेभ्यः व्याधिनेभ्यः व्याधिनेभ्यो विविध्यन्तेभ्यश्च विविध्यन्तेभ्यः व्याधिनेभ्यः व्याधिनेभ्यो विविध्यन्तेभ्यश्च व्याधिनेभ्यः विविध्यन्तेभ्यश्च
विविध्यन्तेभ्यो विविध्यन्तेभ्यश्च वश्च विविध्यन्तेभ्यो विविध्यन्तेभ्यश्च वश्चतवो नमो नमो वश्चतवो नमः नमो नमो वो नमो नमः नमो नमः गणाभ्यो नमो नमः गणाभ्यस्त्रगुं हरेभ्यस्त्रगुं हरेभ्यो नमो नमः गणाभ्यस्त्रगुं हरेभ्यः गणाभ्यस्त्रगुं हरेभ्यस्त्रगुं हरेभ्यः गणाभ्यस्त्रगुं हरेभ्यश्चतुर्गुं हरेभ्यः गणाभ्यस्त्रगुं हरेभ्यश्च हरेभ्यश्चतुर्गुं हरेभ्यस्त्रगुं हरेभ्यस्तवो वश्चगुं हरेभ्यस्त्रगुं हरेभ्यस्तवः वश्चतवो नमो नमो वश्चतवो नमः नमो नमो वो नमो नमः नमः वृत्सेभ्यो वृत्सेभ्यो नमो नमो वृत्सेभ्यो वृत्सवरिभ्यो वृत्सवरिभ्यो वृत्सेभ्यो नमो नमो वृत्सेभ्यो वृत्सवरिभ्यः वृत्सवदिभ्यो वृत्सवदिभ्यो वृत्सेभ्यो वृत्सेभ्यो वृत्सवदिभ्यश्च वृत्सवदिभ्यो वृत्सेभ्यो वृत्सेभ्यो वृत्सवदिभ्यश्च समदिभ्यश्च वृत्सवदिभ्यो वृत्सवदिभ्यश्च नमो वृत्सवदिभ्यो वृत्सवदिभ्यश्च वृत्सवदिभ्य इति वृत्सवदेभ्यः नमो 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 नमः नमो नमो वो नमो नमः प्रातेभ्यो प्रातेभ्यो नमो नमो प्रातेभ्यो प्रातपदिभ्यो प्रातपदिभ्यो प्रातेभ्यो नमो नमो प्रातेभ्यो प्रातपदिभ्यः प्रातेभ्यो प्रातपदिभ्यो प्रातपदिभ्यो प्रातेभ्यो प्रातेभ्यो प्रातपदिभ्यश्च प्रातपदिभ्यो प्रातेभ्यो प्रातेभ्यो प्रातपदिभ्यश्च प्रातपदिभ्यो प्रातपदिभ्यश्च वो वश्च प्रातपदिभ्यो प्रातपदिभ्यश्च प्रातपदिभ्यः वश्चतवो नमो नमो वश्चतवो नमः नमो नमो वो नमो नमः नमो नमः गणेभ्यो गणेभ्यो नमो नमो गणेभ्यो गणपतिभ्यो गणपतिभ्यो गणेभ्यो नमो नमो गणेभ्यो गणपतिभ्यः गणपतिभ्यो गणपतिभ्यो गणेभ्यो गणेभ्यो गणपतिभ्यश्च गणपतिभ्यो गणेभ्यो गणेभ्यो गणपतिभ्यश्च गणपतिभ्यश्च गणपतिभ्यो गणपतिभ्यश्च नमो वश्च गणपतिभ्यो गणपतिभ्यश्च गणपतिभ्य इति गणपतिभ्यः नमो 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 वश्च नमो नमः नमो नमो वो नमो नमः नमो नमः विरूपेभ्यो विरूपेभ्यो नमो नमो विरूपेभ्यो विश्वरूपेभ्यो विश्वरूपेभ्यो विरूपेभ्यो नमो नमो विरूपेभ्यो विश्वरूपेभ्यः विश्वरूपेभ्यो विश्वरूपेभ्यो विरूपेभ्यो विरूपेभ्यो विश्वरूपेभ्यश्च विश्वरूपेभ्यो विरूपेभ्यो विरूपेभ्यो विश्वरूपेभ्यः इति विरूपेभ्यः विश्वरूपेभ्यश्च विश्वरूपेभ्यो विश्वरूपेभ्यश्च वो वश्च विश्वरूपेभ्यो विश्वरूपेभ्यश्च विश्वरूपेभ्य इति विश्वरूपेभ्यः नमो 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 वश्च नमो नमः नमो नमो वो नमो नमः महद्भ्यो महद्भ्यो नमो नमो महद्धः क्षुल्लकेभ्यः क्षुल्लकेभ्यो महद्भ्यो नमो नमो महद्धः क्षुल्लकेभ्यः क्षुल्लकेभ्यः क्षुल्लकेभ्यो महद्भ्यो महद्भ्यः क्षुल्लकेभ्यश्च क्षुल्लकेभ्यो महद्भ्यो महद्भ्यः क्षुल्लकेभ्यश्च इति महदेभ्यः क्षुल्लकेभ्यश्च क्षुल्लकेभ्यः क्षुल्लकेभ्यश्च वो वश्च क्षुल्लकेभ्यः क्षुल्लकेभ्यश्च